ॐ सर्वत्र गोविन्दनाम सङ्कीर्तनम्। गोविन्दा गोविन्दा नारायणाखिल गुरो भगवन्नमस्ते। 86வது தசகம், சால்வாதி வர்ணனம், முதல் ஸ்லோகம். साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानम् विन्दन् सौभं समायी त्वयि वसति कुरुं त्वत्त्वत्पुरीमभ्यभाङ्क्षीत्। प्रद्युम्नस्तं निरुन्दन् निखिल यदुभटैः न्यग्रहीदुग्रवीर्यम् तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तम्। இரண்டாவது ஸ்லோகம். तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यम् सौभेशं तं न्यरुन्धाः स च किल गदया शार्ङ्गमभ्रंशयत्ते। मायातातं व्यहिंसीदपि तव पुरतः तत्त्वयापि क्षणार्धम् नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीत्। மூன்றாவது ஸ்லோகம். क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मङ्क्षुसाल्वेऽपि चक्रेण उत्कृते दन्तवक्त्रः प्रसभमभिपतन् नव्यमुञ्चद्गदां ते। कौमोदक्याहतोऽसौ अपि सुकृतनिधिः श्चैद्यवत् प्रापदैक्यम् सर्वेषामेव पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः। நான்காவது ஸ்லோகம். त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृथा श्चेलमालामनन्ताम्। अन्नान्तप्राप्तशर्वं शजमुनिचकित द्रौपदी चिन्तितोऽथ प्राप्त शाकानमश्नन् मुनिगणमकृताः तृप्तिमन्तं वनान्ते। ஐந்தாவது ஸ்லோகம். युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्थम्। भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेन व्यावृण्वन् विश्वरूपम् मुनिसदसि पुरीं क्षोभयित्वा गतो भूः। ஆறாவது ஸ்லோகம். जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा। को वध्य कोऽत्र हन्ता तदिह वधभियं प्रोज्य मय्यर्पितात्मा धर्मं युद्धं चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपम्। ஏழாவது ஸ்லோகம். भक्तोतं सेथ भीष्मे तव धरणिभर क्षेपकृत्यैकसत्ते नित्यं नित्यं विभिन्दति अयुतसमधिकम् प्राप्तसादे च पार्थे। निःशस्त्रत्वत्प्रतिज्ञां विजहदरिवरम् धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदादपागाः. एटावद् श्लोकम्. युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्त चक्रस्तगितरविमहाः प्रार्थयत् सिन्धुराजम् नागास्त्रे कर्णमुग्धे क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्. ஒன்பதாவது ஸ்லோகம். युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्तायि सूत क्षयगृदथ सुतं तत्पदे कल्पयित्वा यज्ञग्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमम् वीक्ष्य यात पुरीं ते. பத்தாவது ஸ்லோகம். संसुप्त द्रौपदेय क्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृत विजयो मौलिरत्नं च जह्रे उच्छित्यै पाण्डवानां पुनरपि च विशति उत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाश्चक्रपाणिर्विभो त्वम्. கடைசி ஸ்லோகம், 11வது ஸ்லோகம். धर्मौघं धर्मसूनोः अभिदधदखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कल ब्रह्मभूयम् संयाज्याताश्वमेधौ स्त्रिभिरतिमहितैः धर्मजं पूर्णकामम् सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्. ॐ सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द. नारायणाखिल गुरो भगवन्नमस्ते.